गॉड। महोदय वदतु। प्रथमं श्लोकं वदामि। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। प्रथम श्लोक अस्ति स्वामी नारायण साक्षात् अक्षर पुरुषोत्तमः सर्वेभ्यः परमां शान्तिम् आनन्दं सुखमर्पयेत्। एतेषु श्लोकेषु प्रथम शब्द स्वामी नारायण ये प्रथमा विभक्ति एकवचन अस्ति। अनन्तरं साक्षात् शब्द ते अव्यय अस्ति। अनन्तरम् अक्षर पुरुषोत्तमः ते प्रथमा विभक्ति एकवचन अकारांत शब्द अस्ति। ये प्रथम पंक्ति मध्ये स्वामी नारायण साक्षात् अक्षर पुरुषोत्तम, स्वामी नारायण एव अक्षर पुरुषोत्तम, अक्षर पुरुषोत्तम एव स्वामी नारायण। स्वामी नारायण इत्युक्ते किं? स्वामी च नारायण द्वौ शब्दौ तत्र स्तः। स्वामी रूप भवतु नारायणस्य भक्तिं करोतु। अक्षर पुरुषोत्तम अक्षर रूप भवतु पुरुषोत्तमस्य भक्तिं करोतु। अक्षर पुरुषोत्तमस्य वार्ता कुत्र अस्ति? गीतायां ते अस्ति। गीतायाम् अष्टमोऽध्याय अक्षर ब्रह्म योग, 15 अध्याय पुरुषोत्तम योग। अनन्तरं सर्वेभ्यः परमां शान्तिम् आनन्दं सुखम् अर्पयेत्। सर्वेभ्यः सर्व शब्द नाम चतुर्थी विभक्ति बहुवचन। परमां इत्युक्ते परमां इज ए विशेषण अस्ति। शान्तिम् आनन्दं सुखं विशेष्य अस्ति। अर्पयेत् विधिलिङ्गकार प्रथम पुरुष एक वचन क्रियापद अस्ति। स्वामी नारायण एव अक्षर पुरुषोत्तम सर्वे जनाः शान्तिम् आनन्दं च सुखम् अर्पयेत्। एतत् श्लोकस्य अर्थः अस्ति। अस्तु। बहु सम्यक् महोदय, धन्यवादः। श्लोकः अपि सुन्दरः अस्ति भवतः। अति उत्तमम्। धन्यवादाः। एकनिमिषम्, अहं स्टाप् शेर् करिष्यामि। बाला महोदय। नमो नमः। बालाजी महोदय नमो नमः। क्षम्यतां विलम्बेन आगतः, क्षम्यतां। चिन्ता नास्ति। वार्तां वदति वा भवान्? महोदय, मया केवलं मुख्यवार्ताः हि पठितव्यानि किल? तदेव अन्यत् किमपि न। ओके धन्यवादः। ओके वदामि। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः बालाजिः। संस्कृतवार्तायाः आकाशवाणीतः संस्करण मिदं प्रसारयते। रक्षालङ्कारण समारोहे अदभ्यसाहसवीरतायै 36 वीरता पुरस्कारः राष्ट्रपति प्रदत्तवती। अष्टादश्याः लोकसभायाः प्रथम सत्रस्य समापनं। 22 संसदः संस्कृतभाषायां शपथं स्वीकृतवन्तः। हिमालयसानुषु संस्कृतलेखितः ध्वजः आरोपितः। बहु सम्यक् महोदय। तत्र एकवारम् आङ्ग्लभाषायामपि एकवारम् अनुवादम् अपि करोतु सर्वेभ्यः कृते, सर्वेभ्यः अवगमनार्थं। कृतवान्। प्रथमा वार्ता संस्कृतवार्तायाः आकाशवाणीतः संस्करण इदं प्रसारयते. So Akashawani is started or this news Varta in Sanskrit
online or maybe live, I would like to say. Next one, Rakshalankarana Samarohe, means that Defense Ministry's function. Adabhya Sahasa Viratayi, those who like let's say bravery, those who showed that bravery. For them. Shat yeah. 36 Virata Puraskara, so bravery award, Rashtrapati Pradattavati. So Rashtrapati awarded 36 people who showed bravery in their real life in a defense ministry's function. अष्टादश्याः लोकसभायाः प्रथमसत्रस्य समापनं. So recently the 18th Lok Sabha has been formed. The first session has come to end, and during that session, 22 Sansadah, the MPs, Sanskrita Bhashayam Shapatam Srikitavantah. So they took the oath in Sanskrit. Bahu samyak. Himalaya Sanushu Samskrita Lekhitah Dvajah Aropitah. In one of the Himalaya peaks, so there's a group which hoisted our flag, which is written in Sanskrit. So completely they have written many words and sentences in Sanskrit. That one they actually hoisted in Himalaya recently. Bahu uttamam. धन्यवादाः. धन्यवादः महोदय. भवन्तौ गौ अपि बहु सम्यक् रीत्या कृतवन्तौ. मम आहृदयं धन्यवादाः. इदानीं सर्वेभ्यः गुरुपूर्णिमायाः शुभाशयाः. अग्रिमवासरे यदा वयं मिलामः तदा के कुर्वन्ति, अन्वयः अन्वयं का करोति, कः करोति? अन्वयः अहमेव वदामि वा? श्लोकस्य अन्वयः अहमेव वदामि वा? बिन्दु महोदय भवती करोति वा? न माता, न माता, तत्र अहं वदामि, एकं वदामि. न चिन्ता नास्ति. तत्र ग्रीन् मेसेज् नाम एकं वेब्सैट् अस्ति. ग्रीन् मेसेज् GREENMESG तदस्ति. बहु सम्यक् अस्ति. अहम् एकवारं स्क्रीन् शेर् करिष्यामि. तत्र कश्चन क्लेशः अस्ति चेत् अहं मार्गदर्शनं कर्तुं कदापि अहं रेडी अस्मि. एकनिमिषं. ग्रीन् मेसेज् इति अस्ति खलु अत्र. अत्र स्तोत्रास् इति अस्ति. अत्र पश्यन्तु. यु केन् पिक् एनीवन्. अत्र किमपि एकं तत्र चिनोतु. गणेश, तत्र अगजाननपद्मार्कम् अत्र पश्यतु. अत्र सर्वमपि अस्ति. प्रतिपदस्य अर्थः अपि अस्ति. मीनिङ्ग् इति तत्र केवलम् आङ्ग्लभाषया एव लिखितमस्ति. केवलं भवत्याः कृते किम् आवश्यकं, तत्र संस्कृतेन कथं वक्तव्यं, किञ्चित् अनुवादं करणीयं. कर्तुं शक्नोति वा? तत्र क्लेशः अस्ति चेत् पूर्वमेव मया सन्देशं प्रेषयतु. साहाय्यं कर्तुं शक्नोमि. शक्यते वा? प्रतिशब्दस्य उपरि कर्सर् स्थापयति चेत् अर्थः आगच्छति महोदय. अत्र पश्यति वा? तथैव तत्र केवलम् अत्र अस्ति खलु. As the rays from the lotus face of Gauri, तादृशमपि न आवश्यकं. You can look for meaning also in Sanskrit somewhere else. But that exercise of trying to do it on your own will help you. अन्यत् किमपि न. भवती इदानीं करोति वा, अग्रे करोति वा? अग्रे करोति वा? चिन्ता नास्ति. रामचन्द्रन् महोदय, भवान् करोति वा? भवान् श्लोकस्य अन्वयः करोति वा? प्रयत्नं करोतु. सम्यक् महोदय. तदनन्तरं सुन्दरी महोदय, भवती करोति वा तत्र वार्ता, मुख्यवार्ता? तत्र अस्माकम् आकाशवाणी अपि भवति खलु. रामचन्द्रन् महोदय प्रेषयति प्रतिवारं. तस्मात् वाक्यद्वयं वा वाक्यत्रयं वा वक्तुं शक्नोति. मौखिका अस्ति भवती. म्यूट् मध्ये अस्ति, न श्रूयते. भवती म्यूट् मध्ये अस्ति महोदय. This is for next week, is it? Next class. आम्, शक्यते वा? सम्यक् महोदय, धन्यवादाः. सुन्दरी महोदय भवती उत्तमं. तो अग्रिमे वासरे
नेक्स्ट क्लास एव आमाम् अद्यतनस्य तु अभवत् खलु अग्रिमे अहं करोमि अग्रे करोतु इदानीं रामचन्द्रन् महोदय तद् एण्ड् सुन्दरी महोदय अहमेव करोमि महोदय न अहं लिखितवती अस्मि भवती अग्रिमं करोतु ओके सम्यक् उत्तमम् इदानीं वयं पुस्तके गच्छामः वा पुस्तकं प्रति गच्छामः वा धन्यवादः बहु सम्यक् रीत्या कृतवन्तौ भवन्तौ इदानीं कुत्र स्मः विस्मृतवती अस्मि कर्मणि प्रयोगे वर्तमानकाले स्मः खलु तत्र विशेषः इति पुटसङ्ख्या 22 वा आम् समाप्तः पुटसङ्ख्या 22 तत्र विशेषः इति समाप्तः खलु विशेषः इति समाप्तम् अभ्यासः 11 सम्यक् उत्तमं तत्र टेक्नोस्पार्क् इति कोऽपि वा कापि वा आगता ध्रुव नूतनं वा ओ न ध्रुवः इति कः भवती पूर्वे आगता वा ध्रुवा इति नमस्ते महोदय नमो नमः दिस् इस् माय फर्स्ट क्लास भवती पूर्वे एव पञ्चीकरणं कृतवती आसीत् वा फॉर दिस सस्यम 6 न एतत्तु सस्यं 6 नास्ति एतत्तु सम्भाषणवर्गः अस्ति I know but I had signed up for Sasyam 6 and they had asked if I wanted to do Sambhashanam. I had opted for Sambhashanam. So is this a more advanced class and am I in the wrong class? अत्र किञ्चित् वयं चिन्ता नास्ति भवती वक्तुं शक्नोति वा किञ्चित् संस्कृतेन न वदामि So they had given an option for Sambhashanam to opt for it, right? Other classes when you fill up the Google form. आम् तत्र भवति इति चिन्तयामि परन्तु तत्र ऐ थिङ्क् तत्र लिखितमस्ति लता कक्षायाः छात्राः अथवा ये अग्रे सन्ति तेषां कृते भवति इति Okay, then I will check and न भवती you can stay here for this class if you want and listen अत्र परन्तु पश्यतु यदि शक्यते चेत् अग्रे गन्तुं शक्नोति महोदय टेक्नोस्पार्क् भवती भवतीं जानामि नाम केवलं विस्मृतवती क्षम्यतां महोदय महोदय आम् मम नाम रुक्मिणी आम् नूतनछात्रा अहमपि आम् भवती तु उत्तरीयस्थानीया अस्ति खलु इदानीं कस्यां कक्षायाम् अस्ति भवती कमलं मध्ये अस्ति खलु चिन्ता एव नास्ति भवती सर्वं तत्र प्रयोगान् जानाति खलु कर्मणि प्रयोगः तत्सर्वमपि जानामि सम्यक् उत्तमं शैलेश महोदय भवान् किमपि वक्तुम् इच्छति वा सम्भाषणसोपान पुस्तकं PDF आरोपितवती अस्मि खलु गूगल क्लासरूम अहं दर्शयिष्यामि एकनिमिषम् भवान् यदा गूगल क्लासरूम मध्ये गच्छति एकनिमिषम् ऐ एम् इन् द राङ्ग् वन् क्षम्यताम् अत्र भवान् अस्ति वा अस्तु अस्ति वा भवान् अस्मि वा अस्मि इति वदतु तत्र स्ट्रीम् मध्ये यदि पश्यति चेत् अत्र सम्भाषणसोपानपुस्तकस्य PDF इति स्थापितं न चिन्ता नास्ति अहम् इदानीं शेर् स्क्रीन् करोमि परन्तु अग्रे यदा भवान् द्रष्टुम् इच्छति चेत् अत्रैव अस्ति आरोपितमस्ति सर्वेभ्यः द्रष्टुं शक्यते खलु मम स्क्रीन् दृश्यते वा आम् दृश्यते भुक्तकाले इदानीं वयम् अत्र स्मः खलु 11
एकादशतम अभ्यासे, एकादशतमे अभ्यासे। अहमपि संस्कृते छात्रा एव अस्मि, तु अहं किमपि अशुद्धं वदामि चेत् कृपया सूचयन्तु। अत्र अहमपि छात्रा एव, छात्रारूपेण एव मामपि स्वीकरोतु। तु अग्रे आरम्भं कुर्मः। महोदय कृपया बृहत् करोतु। ओहो हो, क्षम्यताम्। दृश्यते वा महोदय? धन्यवादः महोदय। विस्तरण करोतु। अत्र दृश्यते वा? अस्तु अस्तु, सम्यक् सम्यक्। अस्तु, रुक्मिणी महोदय, क्षम्यतां, रुक्मिणी वा रुक्कु वा, कथं? रुक्मिणी इदानीं रुक्कु भवति, अहं रुक्कु एव। रुक्कु महोदय। तस्याः पेट् नाम अस्ति। महोदय, रुक्कु महोदय अस्माकं पेट् नेम् एव भवतु। रुक्कु महोदय भवती वदतु, आरम्भं करोतु। तत्र केवलं इन्स्ट्रक्षन्स्, तत्र कथं करणीयम् इति एकवारम् उदाहरणं पाठयित्वा तदनन्तरं प्रथमं। पेट् नेम् इत्यर्थः अनर्थः भवति। पेट् नेम् इति उच्यते चेत् अनर्थः भवति। पेट् नेम् न, प्रेमस्वरूपनाम। प्रेमस्वरूपः, आम्। प्रीत्या वदामः, प्रीत्या वदामः। पेट् नेम् इति अनर्थः भवति। आम्, पेट् नेम् नास्ति, अस्माकं पेट् न। आम्, उचितम्। अतः वर्तमानकालस्य कर्तरिप्रयोगस्य क्रियापदानि निर्दिष्टानि सन्ति। तेषां पुरतः मूलधातवः अपि निर्दिष्टाः सन्ति। रिक्तेषु स्थानेषु कर्मणि रूपाणि लिखन्तु। उदाहरणं लिखति, लिक् धातुः लिख्यते, ईक्षते, ईक्ष् धातुः इक्ष्यते। अग्रे प्रथमं करोतु। अहम् एकवारं केवलं वदामि, अत्र केचन जनाः, केषाञ्चन जनानां कृते नूतनमस्ति कर्मणि प्रयोगः। तत्र केवलं पुनस्मारणम् एकवारं पश्यामः। कर्मणि प्रयोगे तत्र प्रयोगस्य वयं कथं सस्यं मध्ये वयं यदा पठामः तत्र कर्तरिप्रयोगः भवति। कर्ता एव तत्र कर्ता इत्यस्य एव तत्र प्रथमा विभक्त्यां भवति खलु। तत्र कर्ता शब्दस्य अनुसरति कः? क्रियापदं खलु। क्रियापदं कर्तारम् अनुसरति वचने पुरुषे। तत्र तदनन्तरं किं, यदि किम् आसीत् विस्मृतवती, क्षम्यतां। तत्र यदा कर्तरिप्रयोगे स्मः तत्र कर्मपदम् अस्ति चेत् तत्र कर्मपदस्य वचनं पुरुषस्य तत्सर्वं न आवश्यकं। क्रियापदं तद् न अनुसरति, क्षम्यतां। परन्तु कर्मणि प्रयोगे कथं भवति? कर्मणि प्रयोगे कर्मपदमेव मुख्यं भवति, तु कर्मपदस्य प्रथमा विभक्ति भवति। तदनन्तरं क्रियापदं किं करोति? क्रियापदं कर्मपदमेव अनुसरति, वचने अपि पुरुषे अपि, द्वयोरपि। तदनन्तरं किं भवति? यदा वयं कर्मणि प्रयोगे परिवर्तनं कर्तुम् इच्छामः तो किं भवति, कथं भवति? यदि परस्मैपदी शब्दः भवति, परस्मैपदी धातुः भवति, तत्र पठ् धातुः, तत्र अग्रे य इति योजयामः, अन्ते आत्मनेपदी रूपाणि एव भवन्ति। तदनन्तरं यदि आत्मनेपदिनः भवन्ति कर्तरिप्रयोगे, तत्रापि समानरीत्या ईक्ष् धातुः भवति, ईक्ष् प्लस् य प्लस् ते। तत्र ईक्ष्यते, ईक्ष्येते, ईक्ष्यन्ते, ईक्षसे, ईक्ष्येथे, तादृशमेव सर्वाणि रूपाणि भवन्ति तदेव। तो इदानीं रुक्मिणी महोदया उक्तवती लिख् धातोः लिख्यते भवति, ईक्ष् धातोः ईक्ष्यते भवति। तो सर्वे अपि इदानीं क्रमशः वयं वदामः। रुक् महोदय भवती प्रथमं करोतु। पठति, पठ् धातुः पठ्यते। सम्यक्। बिन्दु महोदय अग्रिमम्। खादति, खाद् धातु खाद्यते। एतादृशम् इदानीं कुर्मः। रामचन्द्रन महोदय अग्रिमं। गच्छति, गम् धातु। चिन्ता नास्ति, एतादृशमेव कुर्मः।
चिन्ता नास्ति। ओके ओके पञ्चमम् अहं न पश्यामि चिन्ता नास्ति। सह्यते सम्यक्। बाला महोदय अस्ति वा? आप्नोति आप्यते। सम्यक्। आप्नोति इत्युक्ते आप्नोति इत्युक्ते टेकिंग। टु obtain प्राप्नोति इत्येव। सम्यक्। अग्रे शैलेश महोदय अग्रिमम्। क्षालयति क्षालयते। क्षाल्यते तत्र सम्पूर्ण लकारः इति ल प्लस् अ इति न भवति, क्षाल्यते इति भवति। एकवारं वदतु महोदय। क्षाल्यते। सम्यक्, उत्तमम्। अग्रे ध्रुव आप्नोति अत्र आप्नयते आप्यते तत्र न अस्ति तत्। तत्र अन्यस्मिन् गणे अस्ति खलु। आप्नोति यदि वयं पश्यामः, क्रीणाति इति अस्ति खलु। आप्नोति समान तदेव वा न जानामि, एकनिमिषम्। आप् धातोः यदि पश्यामः अत्र स्वादिगणे अस्ति खलु आप्नोति। अत्र गणभेदः अस्ति महोदय। अस्तु। प्रतिगणे एकः विकरणप्रत्ययः भवति। There is a different vikarana pratyaya. When before that titah anti, when you have different ganas, if you are in this gana, this is the swadi gana. Always that in the middle, that no will come. Okay. So that's why it looks different. But the dhatu is still up. Okay. So when the dhatu is up, so anytime you're confused, go to ashtadhyayi.com and if you type in apnoti, right? If you type it, it will come here and you'll see the dhatu is up. So when you see the dhatu is up over here, if you go into karmani, bhava karmanoho, you'll see it's apyate. So it's ap plus yakara plus te. Avagatam va? Uttamam. महोदय गणविषये भवती किञ्चित् सूचनां विवरणं ददाति वा? अहं न जानामि। अहं किं करिष्यामि, अग्रिमविरामदिनानि भवन्ति, 10 सप्ताहानन्तरं भवन्ति। तदा अहं किं करिष्यामि, प्रथमसप्ताहे किञ्चित् रिसर्च् कृत्वा तदनन्तरम् अहं वक्ष्यामि। अर्जन् नास्ति महोदय। न अवगतं। मह्यमपि किञ्चित् आवश्यकं तु अहमपि एकवारं दृष्ट्वा एकं PPT अहं रचयित्वा वयं पठामः। तो गणविषये खलु। धन्यवादः। गणविषये स्वादि गण भवती उक्तवती किल। सो विविधानि गणानि विषये। आम् तत्तु अस्ति एव। अहमपि सम्यक् रीत्या न जानामि। अहम् अशुद्धं वक्तुं न इच्छामि खलु। तत्तु अहं दृष्ट्वा अहं वक्ष्यामि। गणविषये अहं सम्यक् न जानामि। चिन्ता नास्ति। यदा अहं वक्ष्यामि खलु 10 वासरानन्तरं, तदा अहं किञ्चित् अहमपि दृष्ट्वा तदा अहं किञ्चित् सम्यक् रीत्या वदामि। पश्यामः। अग्रे सरामः। इदानीं सुन्दरी महोदय वा? सुन्दरी महोदय भवती वदति वा? शालयति। शालभवत् महोदय शालभवत्। अग्रे आलोचते। आलोचते आ प्लस् लोच्। आलोच्यते। आलोच्यते। तत्र किञ्चित् स्पष्टं वदतु। आलोच्यते। सम्यक्। आलोचते इत्युक्ते किम्? थिङ्किङ्ग् अण्ड् प्लानिङ्ग्। उत्तमं। तो लोचनम् इत्युक्ते तत्र दृष्टिः इति भवति, परन्तु आलोचनम् इति तत्र मन्त्रालोचनं तत्सर्वम् अस्ति खलु। तत्र गुप्तवचनम् इति तत्र तादृशं भवति। तो तदेव। उत्तमं, सम्यक्। सर्वे अवगच्छन्ति खलु? अग्रे सरामः वा? आलोच्यते। महोदय अहमस्मि कुलशेखरः। कुलशेखर महोदय भवान् वदतु अग्रिमम्।
ऊहते ऊहधातु भवान् एकवारम् एतत् एषः क्रमशः गच्छामः डौन् सो मम मम पुस्तके ऊहते इति ओके त्रयोदशे वाक्ये त्रयोदशे पङ्क्ते त्रयोदशे ओके आनयति आ प्लस् नि आनयते इदानीं पश्यतु तत्र धातुः कः नि नि इत्यस्य अनन्तरं यकारः भवति तु तत्र योजयित्वा वदतु आन्यते आनीयते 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 कस्मिंश्चित् स्थाने किञ्चित् परिवर्तनं भवति परन्तु अत्र तु सर्वेपि समानरीत्या भवन्ति केवलं धातुः तदनन्तरं यकारः तदनन्तरं ते इति तत्र प्रथमपुरुषे अवगतं खलु आनीयते तत्र आनीयते अग्रे तु अहम् इदानीं किञ्चित् अग्रे नमस्ते महोदय नमस्ते भवत्याः नाम एकवारं मम नाम दिव्या महोदय भवती वदतु महोदय अग्रिमं गायति गायते न महोदय तत्र ददाति इति अस्ति खलु we're going down in the left column 15 ददाति दीयते सम्यक् okay so here it is slightly different I had just told Kulashekar Mahodaya that it's all samanam there it is all the basic form but here it's slightly different da becomes diyate atra samyak ritya uktavati dhanyawadaah to aniyate tatra it's aniyate here da doesn't become dayate it becomes diyate okay there are slight different forms because there are different sutras that come into place in some places so here it is diyate that is how it was agre swapna mahoday bhavati pashyati दृश्यते बहु सम्यक् दृश्यते अग्रे संध्या महोदय जानाति ज्ञायते खलु ज्ञायते बहु सम्यक् ध्रुवा महोदय अग्रिमं गच्छति ध्रुवा महोदय एक संशयः अस्ति वदतु महोदय जानाति शब्दः न्यायते अथवा ज्ञेयते न तत्र ज्ञेयम् इति अस्ति ज्ञेयः ज्ञेयं ज्ञेया इति अस्ति तत्र अन्यत् प्रत्ययः अस्ति परन्तु भावे अथवा कर्मणि प्रयोगे ज्ञायते इत्येव भवति ज्ञायते तत्र अन्यत् नास्ति तत्र दा धातोः केवलं तत्र किञ्चित् परिवर्तनं भवति इदानीम् अत्र अन्ये इदानीं पश्यामः कस्याः अवसरः अहं किं ध्रुवा महोदय वदतु गच्छति रूट् धातु गम् गम्यते सम्यक् गम्यते बहु सम्यक् उत्तमम् अग्रे अहं कस्याः अवसरः अस्ति वदतु महोदय नमति नम् धातु नम्यते नम्यते बहु सम्यक् तत्र भवान् वदतु तत्र तप्रत्ययः मध्ये कथं भवति क्षम्यतां महोदय पुनः वदतु न त प्रत्ययः तवतु प्रत्यय मध्ये कथं भवति नत्वा बहु सम्यक् धन्यवादाः मध्ये मध्ये तादृशम् अहं पृच्छामि चेत् चिन्ता मास्तु अस्माकम् अभ्यासार्थमेव आवश्यकं महोदय बहु सम्यक् अग्रे अहं कस्याः नाम विस्मृतवती रामचन्द्रन् महोदय भवान् कृतवान् वा लभते लभ्यते अग्रिममपि करोतु अहमेव उक्तवती तत्र लभ्यते इति करोति क्रियते बहु सम्यक् क्रियते तत्र क्रियते वा क्रियते वा क्रियते ह्रस्वः खलु क्रियते इति कस्य धातोः भवति न जानामि भवान् जानाति क्रीणाति इति अस्ति खलु
क्रीणाति क्री धातोः क्रीयते क्रीयते इति भवति टु पर्चेस् सम्यक् तु क्री धातोः तत्र दीर्घः क्रीयते इति भवति अत्र दीर्घः सम्यक् टु पर्चेस् तदेव टु पर्चेस् बहु सम्यक् रुक्कु महोदय भवती पुनः आरम्भं करोति वा तत्र शृणोति श्रु धातुः श्रूयते श्रूयते तत्र ह्रस्वः भवति वा दीर्घः भवति वा उकारस्य श्रूयते दीर्घ उत्तमं श्रूयते अत्रापि परिवर्तनं भवति श्रूयते इति तद् अग्रे बिन्दु महोदय भवती करोति वा चिन्ता ऊहते ऊह् धातु ऊह्यते बहु सम्यक् उत्तमम् अग्रे इदानीं क्रमं परिवर्तनं भवति गायति गै धातु गीयते गीयते बहु सम्यक् तत्रापि परिवर्तनम् अभवत् गीयति अस्ति गीयते इति भवति तो there how do you know when it is different and when it is not कथं जानीमः remember Anu remember Anu you'll get the answer remember Anu अभ्यासे अनुभवेन एव अभ्यासं कृत्वा कृत्वा एव वयं ज्ञातुं शक्नुमः by practice yes अभ्यासः एव आवश्यकः अत्र अन्यत् अहमपि अनुभवम् इति योजयामि अनुभवं बहु सम्यक् उत्तमम् अग्रे योज् धातु कस्य अवसरः शैलेश महोदय वा भवान् करोति वा योजयति योज योज्यते योज्यते सम्यक् अग्रे सुन्दरी महोदय भवती करोति वा पिबति पादादु पीयते अत्र पश्यतु दा धातुः दीयते भवति पा धातुः पीयते भवति सम्यक् परन्तु तादृशं सर्वत्र एव इति न वक्तुं शक्यते आकारान्त धातुः सर्वत्र इ इति भवति इति न वक्तुं शक्यते तत्रापि अभ्यासः एव अस्माकं गुरुः भवति अन्यत् किमपि न स्वप्ना महोदय एकं शङ्का अस्ति एका शङ्का वदतु पिबति पास्यते किं प्रयोगं पास्यते भवती वदतु तत्र अन्यत्र दास्यते इति भवति दास्यते इति तत्र पश्यामः लृट् लकारे अस्ति परन्तु तत्रापि एकवारम् अहं पश्यामि किमर्थम् इत्युक्ते तत्रापि पास्यति इति अस्ति पास्यते कर्मणि प्रयोगः लृट् लकार कर्मणि प्रयोगः भवति भविष्यत्काले लृट् लकारे तत्र परन्तु कर्मणि प्रयोगे एव भवति यतः कर्तरि प्रयोगे तु अत्र परस्मैपदिनः अस्ति परस्मैपदी धातुः अस्ति तस्मात् लिट् लकारे एतत्तु पास्यति इति भवति तु पास्यते इति लृट् लकारे परन्तु कर्मणि प्रयोगे भवति इदानीं सर्वेषां कृते तत्र मा गच्छन्तु चिन्ता नास्ति केवलम् इदानीं पीयते इत्येव आवश्यकम् अग्रे यदा वयं कुर्मः अग्रे वयं यदा भविष्यत्कालं कुर्मः तदा भवन्तः सर्वे ज्ञातुं शक्नुवन्ति इदानीं उत्तमम् अग्रे सरामः तत्र अग्रे कः का अहं विस्मृतवती स्वप्ना महोदय पृच्छ्यते सम्यक् पृच्छ्यते बहु सम्यक् ओके अत्र अस्ति इदानीं द्वादशे अभ्यासे स्मः अत्र तु वाक्यं रचयामः कर्तरि प्रयोगे अस्ति कर्मणि प्रयोगे इदानीं परिवर्तनं कृत्वा वयं वदामः अग्रे कः का कुलशेखर महोदय वा आं महोदय वदतु महोदय प्रथमं तु इन्स्ट्रक्षन्स् पठतु अधो निर्दिष्टानि कर्तरि प्रयोग वाक्यानि कर्मणि प्रयोग वाक्यत्वेन लिखत उदाहरणम् एकनिमिषं तत्र कर्मणि प्रयोग वाक्यत्वेन इत्युक्ते किम्
उक्तवन्तः वयं पूर्वस्यां कक्ष्यायां खलु त्व इति कथं भवति तत्र त्व इत्युक्ते किमर्थम् कापि वदतु केपि वदतु चिन्ता नास्ति आफ्टर कंप्लीटिंग परिवर्तनं करणीयं परिवर्तनं करणीयं कर्मणि प्रयोगवाक्येन लिखन्तु इति नास्ति कर्मणि प्रयोगवाक्यत्वेन लिखन्तु इति अस्ति तत्र वाक्यत्वम् इत्युक्ते तत्र धर्मः अस्ति what the type into the type of karmani prayoga okay don't make it into the karmani prayoga vakyam don't make it into any other vakyam make that same vakyam kartari prayoga vakyam yadasti tadeva tasya eva vakyam vakyasya parivartanam karaniyam into the form of the karmani prayoga vakyam. So how do you say into the form of? You use the tva at the end. It is that bhava. It is bhava vachaka. It is added on to the end of nama padanis. So patam patitah patam patitam. Tattu agre bhavati. Agre bhavati. Okay. Ta pratyah agre bhavati. Tattu bhutakaale bhavati खलु. Okay. Astu. इदानीं केवलं वर्तमानकाले स्मः. तु Okay. तदेव इदानीं कुलशेखर महोदय तत्र उदाहरणं पठित्वा प्रथमं वाक्यमपि करोतु उदाहरणं बालकः कथां लिखति इन कर्मणि प्रयोगं बालकेन कथा लिख्यते तत्र कथम् अभवत् वदतु एकवारं बालकः कथां लिखति तत्र कर्ता कः बालकः तो इदानीं यदा वयं कर्मणि प्रयोगे परिवर्तनं कुर्मः तत्र कर्ता इत्यस्य का विभक्तिः भवति बालकः प्रथमा in कर्तरि प्रयोगः it is प्रथमा एकवचनं then in कर्मणि प्रयोगः how will it change what has happened to it look at it what has happened to it from balakah it has become बालकेन what is तत्र विभक्तिः का क्षम्यतां तृतीया विभक्ति खलु महोदय so balakah the karta has then changed into tritiya vibhakti balakena by the balakah तदनन्तरं कथाम् इति अस्ति कथाम् इति तत्र is what तत्र कस्यां विभक्त्याम् अस्ति कथाम् इति प्रथमायां वा द्वितीयायां वा which vibhakti is it कथाम् द्वितीया vibhakti because what is the form of the word there karta is the balakah katha is what there karma padam so in karmani prayoga the karma padam becomes the most important so that becomes that becomes prathama vibhakti so katham becomes katha the katha so and then likhati you will change that into the karmani format likhyate does that make sense so balakah katham likhati so there if you look at it the moola vakyam the basic vakyam there is balakah likhati the boy writes what does the boy write balakah kam likhati balakah katham likhati idanim vayam karmani prayoge gachamah तत्र किम् अस्ति what is the मूलवाक्यं what is in प्रथमा विभक्ति कथा लिख्यते इति मूलवाक्यम् अस्ति so you take those two words कथा लिख्यते the story is written इति अस्ति तत्र कथा लिख्यते केन बालकेन by whom the balakah so that is how you change it here the first prathama vibhakti is balakah किं करोति बालकः लिखति so that is the main thing बालकः किं लिखति बालकः कां लिखति बालकः कथां लिखति now the same thing now the karma padam takes precedence katha likhyate katha is written katha likhyate kena likhyate balakena likhyate so do the same thing for the first sentence tatra saha patam patati tell me the moola vakyam there what is the who is the karta कर्ता इज सह थर्ड पर्सन सह किं करोति
पाठं पठति सः पठति पठति सः पठति सो कर्ता इस् सः किं करोति तस्य क्रियापदं तत्र पठति सः किं करोति सः किं पठति पाठं पठति कर्मपदं पाठम् इदानीं कर्मपदस्य मुख्यत्वं भवति प्राधान्यं तत्र पाठम् इति भवति प्रथमाविभक्त्यां कथं भवति लिङ्गं किं पाठ शब्दस्य पाठः प्रथमाविभक्ति भवति सम्यक् सो न मूलवाक्यं वदतु पाठः पठ्यते पाठः केन पठ्यते सः how it will change that I'm not able to सः तौते वदतु सः तौते तं तौतान् तेन ताभ्यां तैः सो सम्पूर्णं वाक्यं वदतु इदानीं तेन पाठं पठ्यते बहु सम्यक् धन्यवादाः उत्तमम् अवगतं वा No, he said पाठं पठ्यते ओ सम्यक् तत्र पाठं तेन पाठः पठ्यते धन्यवादाः महोदय तेन पाठः पठ्यते तदेव आवश्यकं सर्वे अपि शृण्वन्तु सर्वे अपि अस्माकं यदि दोषाः भवन्ति कृपया सूचयन्तु सम्यक् उत्तमम् अग्रे कः का हू वास् नेक्स्ट् क्षम्यताम् ऐ फॉरगॉट अहमपि विस्मृतवान् महोदय मम भवान् वदतु महोदय एषः विषयं स्मरति मूलवाक्यम् उक्त्वा सर्वेषां कृते किञ्चित् एषः प्रथमाविभक्त्या अस्ति विषयं एषः कर्ता विषयं कर्मपदं स्मरति क्रियापदं सो एषः प्रथमाविभक्त्याम् अस्ति विभक्त्याः अस्ति सो एषः तेन विषयं नपुंसकलिङ्ग इति मन्ये पुल्लिङ्ग विषयः तेन विषयः स्मर्यते एतेन विषयः स्मर्यते उत्तमम् एतेन विषयः स्मर्यते तत्र एषः स्मरति एषः किं स्मरति विषयं स्मरति तु विषयः इदानीं प्राधान्यं विषयः स्मर्यते विषयः केन स्मर्यते एतेन स्मर्यते तादृशं कुर्मः अग्रे सरामः महोदय अहं मम अभ्यास समये अहम् एकं सूत्रं अनुसरामि वक्तुं शक्नोमि वा वदतु महोदय तत् विषये अहं किं करोमि उदाहरणं बालकः कथां लिखति सूत्रं बालकः प्रथमाविभक्त्याम् अस्ति सो एकं कथां द्वे लिखति एकं कर्मणि पदे बालकेन कथा लिखति बालकेन तृतीयाविभक्ति त्रीणि कथा एकं लिख्यते एकं सो I follow 1 2 1 3 1 1 okay but if the okay मम कृते सुलभेन सम्यक् एव अहम् इदानीं यदा अहं पाठयामि किं करोमि इत्युक्ते अन्वयरीत्या अन्वयं दृष्ट्वा वयं यदि अग्रे सरामः तत्र सर्वत्र सुलभं भवति तदेव परन्तु यथा भवान् कृतवान् इदानीं पर्यन्तं तादृशमेव अग्रेभिः सरतु चिन्ता नास्ति सर्वेभ्यः अपि यदि तदेव सुलभः अस्ति चेत् तादृशं कर्तुं शक्यते अग्रे सरामः अग्रे कः का सुन्दरी महोदय वा स्वप्ना महोदय क्षम्यतां महोदय वर्तमानकाले कर्मणि प्रयोगवाक्यत्वं तादृशेन भावेन लिखन्तु इति लिखितमस्ति अस्तु सो for patati other than patyate इतर वर्तमानकाल कर्मणि प्रयोग अन्यत् अपि अन्यस्य धातोः अपि प्रयोगं कर्तुं शक्नुमः वा इति
भवत्याः न न न न न इतर वर्तमान भाव शब्दः वर्तमानकाले कः? भवत्याः प्रश्नः न अवगतः। पुनः पृच्छतु। पठति पठ्यते डायरेक्ट् कर्मणि प्रयोगः वर्तमानकाले वर्तमानकाल कर्मणि प्रयोगवाक्यत्वं कः पठति? तत्र वाक्यत्वम् इत्युक्ते किं? तत्र कर्मणि प्रयोगवाक्यत्वम् इत्युक्ते in that view, in that bhava, so in the bhava of karmani prayoga. Avagatam, but also for pat dhatoho karmani prayoga vakyatvam vartamanakale kaha paఠ्यते एव खलु? सः पठति, तेन पठ्यते. only one. So there is only one. There is no anant itara अन्यरीत्या अपि वक्तुं शक्यते वा इति भवत्याः प्रश्नः वा? अस्तु. I think they mean to say is you need to keep the dharma of the sentence the same. So एकवचने अस्ति चेत् एकवचने एव लिखतु, परन्तु केवलं तत्र प्रयोगपरिवर्तनं करोतु इति अस्ति, तदेव लिखितमस्ति इति चिन्तयामि। पठितः अस्तु, भवती उक्तवती भूतकाल, पठितः अस्ति इत्युक्ते इदानीमेव पठितः अस्ति. So that would be acceptable, right? That is शुद्धमेव. परन्तु तत्रापि भूतकालप्रयोगः अस्ति महोदय. Okay, yeah. So वर्तमानकाले कः प्रयोगः? केवलं लट्लकारः एव भवितुमर्हति, अथवा तत्र भावे प्रयोगः अपि भवितुमर्हति, तत्र त प्रत्ययः भवितुमर्हति. Okay. तो यदि तत्र पतति इति अस्ति खलु, तत्र पतितः पतिता पतितम् इति भवितुमर्हति. तत्र पर्णः पतितः, तत्र वर्तमानकाले भवितुमर्हति भावे प्रयोगः. परन्तु भूतकाले अहं चिन्तयामि त प्रत्ययः यदा वयं कर्मणि प्रयोगे स्मः तु भूतकाले एव भवति इति चिन्तयामि. अहम् एकवारं पुनः पृष्ट्वा आगमिष्यामि. परन्तु त इति भूतकाले एव भवति, केवलं गम् धातोः अपि तत्र भवति. तत्रापि भूतकाले एव प्रयोगः. No, प्रत्यय सर्वदा भूतकालप्रयोग एव, परन्तु no तत्र आगच्छति इति अस्ति. No, it is always bhutakala, not even in bhave. In bhave also it is bhutakala only. It's bhutakala eva, परन्तु asti, if you say, then it just happened iti bhavati. It is not that it is now, it just happened. Idanim ta agata iti asti, she just came iti arthe bhavati. Okay. It is not she is coming iti. Okay. So in Vartamana Kala can be Shatrishana can be in Vartamana Kala or Latlakala only. Okay. Not the pratyaya. I'm sorry, not even in Bhave. Shamita. Okay. For those of you who are confused, don't worry. It will come. We will get to it later. Huh? Okay. Those of you who are not there. Okay. Agre kaha ka, Shamita. I don't have an order because everything got I will tell Mahodaya. Sundari bhavati karo. Tritiyam vakyam. Aham katam janami. Aham is in Prathama Vibhakti. Karta, katam, karma, and janami is Kriyapadam. Then in the in in karmani prayogam, karmani prayoge aham will be aham tritiya bhavati, tritiya vibhakti maya samyak. Katam kata
द्वितीया प्रथमा विभक्ति जानामि ज्ञायते ज्ञायते बहु सम्यक् अत्र तु पुरुषः कः अहं कथां जानामि इत्यस्मिन् अहं एकवच नो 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 पुरुषः प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः उत्तमपुरुषे अस्ति तु अहं जानामि इति भवति अहं जानामि अहं कां जानामि अहं कथां जानामि तो यदा वयं कर्मणि प्रयोगे परिवर्तनं कुर्मः कथाम् इत्यस्य कथा भवति कथा कस्मिन् प्रथमा विभक्ति इट्स नॉट ए पुरुष प्रथमा so purusha will become in prathama purushah so nyayate only it will be not nyaye if it was in correct uttama purushah it would have become nyaye but it is katha not aham katha is the prathama vibhakti shabdah there so following katha nyayate iti bhavati so katha nyayate kena nyayate maya nyayate बहु सम्यक् भवती सम्यक् एव उक्तवती अतः अहं केवलं तत्र किञ्चित् विस्तरेण अन्यत् किमपि भवती किं करोतु अग्रिमवारं यदा भवती वदति खलु तत्र केवलं संस्कृतेन वदतु बिकम्स् इति मा वदतु सो अहम् इत्यस्य मया इति भवति तादृशं वदतु उत्तमम् अग्रे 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 वदामि वा वदतु महोदय सा बालकं पश्यति इति कर्तरिप्रयोगे अस्ति तदा तया बालकः दृश्यते इति भवति वा सम्यक् बहु सम्यक् तो तत्र प्रथमं मूलवाक्यं किम् अत्र सा पश्यति इति अस्ति तादृशं वदतु सा पश्यति सा कं पश्यति बालकं पश्यति इदानीं बालकम् इति तत्र कर्मपदमस्ति तो इदानीं कर्मपदस्य मुख्यत्वं कथं प्रदर्शयामः बालकः इति भवति बालकस्य किं भवति बालकः दृश्यते इदानीं मूलवाक्यं बालकः दृश्यते बालकः कया दृश्यते बालकः तया दृश्यते वा तया दृश्यते अन्वयरीत्या यदि वयं वदामः अस्माकं सम्भाषणस्य अपि अभ्यासः भवति तादृशं वदामः अग्रे अग्रे कः का क्षम्यताम् इदानीं न जानामि वदतु एषा स्यूतं ददाति एषा कर्ता एषा कं ददाति एषा स्यूतं ददाति बहु सम्यक् कर्तरिप्रयोगे कर्मणि प्रयोगे स्यूतः दीयते स्यूतः दीयते सम्यक् कया स्यूतः दीयते एतया स्यूतः दीयते बहु उत्तमं धन्यवादाः एतेन धन्यवादः एषा इति अस्ति खलु एषा इति एतेन एषा इति अस्ति लिङ्गं किं तत्र एषा इत्यस्य पदस्य स्त्रीलिङ्गम् अस्ति स्त्रीलिङ्गं तो तत्र रूपाणि वदामः वा एषा एषा एते एताः अग्रे एताः तदनन्तरं एतया इति भवति तत्र अवगतं वा महोदय क्षम्यतां रामचन्द्रन् महोदय भवानेव पृष्टवान् वा तो एषा इति स्त्रीलिङ्गे अस्ति तो एतया इति परिवर्तनं भवति अवगतं खलु भवानेव महोदय एक संशयमस्ति अत्र शब्दं ददाति अस्ति खलु कर्मणि प्रयोगे दीयते वा दद्यते वा तत्र दा धातुः अस्ति दा धातोः यदा कर्मणि मध्ये यदा वयं परिवर्तयामः दीयते इति भवति कथं दद्यते प्रयोगम् अस्ति दद्यते इति न जानामि अहं पश्यामि इदानीमेव पश्यामः चिन्ता नास्ति
दद्यते इति अस्ति वा इति न जानामि। अत्र दद् धातुः अस्ति, पश्यतु। दद्यते इति अन्यत् तत् अत्रापि दानमेव भवति, परन्तु अत्र तु भादिगणे अस्ति। ददाति इति अन्यस्मिन् गणे अस्ति खलु। इदानीं दद् धातुः दाने एव, दाने इत्यस्मिन् अर्थे एव ददते, ददेते, ददन्ते इति आत्मनेपदीरूपाणि सन्ति एतस्य। तु अत्र यदि वयं कर्मणि प्रयोगे पश्यामः दद्यते इति भवति। तु तत्र अशुद्धम् इति नास्ति। अशुद्धम् इति नास्ति। यदि समानार्थकपदम् उपयोगं कुर्मः, एतया स्यूतः दद्यते इति, तत्र अर्थः समानः एव अस्ति, परन्तु अत्र ददाति इत्यस्ति खलु। तस्मिन् शब्दे दा इति धातुः अस्ति। दा इत्यस्य कर्मणि प्रयोगे यदि वयं परिवर्तयामः तत्र दीयते इति भवति। दीयते। So they want you to use the same dhatu here. They don't want you to change the dhatu. अस्तु महोदय। सम्यक्। Even I didn't know dadyate. उत्तमम्. I didn't even know if there was a form. उत्तमम्। अग्रे रामचन्द्रन् महोदय भवान् कृतवान् वा? बालकः हस्तं क्षालयति। बालकः क्षालयति। बालकः कं क्षालयति? बालकः हस्तं क्षालयति। इदानीं कर्मणि प्रयोगे परिवर्तयामः। कर्मणि प्रयोगे बालकेन हस्तः क्षालयति, क्षाल्यते। क्षाल्यते, बहु सम्यक्। हस्तः क्षाल्यते, तत्र मुख्यमस्ति हस्तः। हस्तः क्षाल्यते केन? बालकेन। बहु सम्यक्, बहु उत्तमं, धन्यवादाः। अग्रे दिव्या महोदय भवती करोति वा? करोमि महोदय। गृहिणी तण्डुलम् आनयति। मूलवाक्यं किं तत्र? एतस्मिन् वाक्ये एतस्मिन् वाक्ये गृहिणी कर्तपदमस्ति, तण्डुलं कर्मपदमस्ति, आनयति क्रियापदमस्ति। तस्य एतस्मिन् वाक्यस्य कर्मणि प्रयोगं गृहिण्या तण्डुलः आनीयते। आम्, तण्डुलः वा तण्डुलं वा इति न जानामि। तत्र द्वयमपि अस्ति खलु, द्वयमपि भवति खलु। पुल्लिङ्गं पुल्लिङ्गं चेत् तण्डुलः अस्ति। नपुंसकलिङ्गं चेत् तण्डुलम् अस्ति। तण्डुलः इति एव अस्ति पुल्लिङ्गे, पश्यन्तु। तण्डुलः इत्यस्ति तत्र। एकवारं शब्दसागरे किञ्चित् क्लेशः भवति। अमरकोशे पश्यामः। अमरकोशे तण्डुलम् इति पुल्लिङ्गे एव अस्ति। तत्र अत्र पुल्लिङ्गे एव भवति। अमरकोशः सम्यक् भवति। तण्डुलः इत्येव अस्ति। तु गृहिणी आनयति। गृहिणी किम् आनयति? तण्डुलं कम् आनयति? तण्डुलम् आनयति। तण्डुलः आनीयते केन अथवा कया? गृहिण्या तण्डुलः आनीयते। सम्यक्, उत्तमम्। अग्रे कस्याः अवसरः? शैलेश महोदय, भवान् न कृतवान् खलु? भवान् करोति वा? अष्टमवाक्यं। काकः आहारं लभते। काकः प्रथमपुरुषः, प्रथमा विभक्ति। आहारं द्वितीया विभक्ति। आहार शब्द। लभते क्रियापद आत्मनेपदी। कर्मणि पदे काकः टर्न्स इन्टू काकेन आहार लभ्यते। आहारः लभ्यते, बहु सम्यक्। काकेन आहारः लभ्यते, बहु सम्यक्। तु काकः लभते, काकः कं लभते? आहारं लभते। तदनन्तरं कर्मणि प्रयोगे कर्मपदस्य प्राधान्यं।
तो आहारः लभ्यते केन काकेन तो काकेन आहारः लभ्यते बहु सम्यक् उत्तमं कस्य अवसरः क्षम्यतां कस्याः एनीबडी हू हैव आई मिस्ड आउट स्वप्ना महोदय भवती करोति वा आम् सा सन्दर्भम् ऊहते सा कर्तरि sorry कर्तृपदं सन्दर्भं कर्मपदम् ऊहते आत्मनेपदी क्रियापदं सम्यक् मूलवाक्यं सा कम् ऊहते सन्दर्भम् ऊहते सम्यक् इदानीं कर्मणि प्रयोगे कस्य प्राधान्यं कस्य पदस्य प्राधान्यं सन्दर्भं प्राधान्यं सन्दर्भः ऊह्यते कया सन्दर्भम् ऊह्यते सन्दर्भः एतया सन्दर्भः ऊह्यते एतया सन्दर्भः ऊह्यते एतया वा एषा वा तया बहु सम्यक् तया सन्दर्भः ऊह्यते तया सन्दर्भः ऊह्यते बहु सम्यक् I know I've missed out other people please tell me who I've missed out कस्य नाम विस्मृतवती अहं कानक् महोदय कञ्चन महोदय नमस्ते अन्तिमं वाक्यं महोदय अस्तु महोदय छात्रः प्रश्नं पृच्छति छात्र कर्तृपदं प्रश्नः कर्मपदं पृच्छति क्रियापदं कर्तरि प्रयोगे अस्ति परस्मैपदी धातुः अस्ति कर्मणि परिवर्तनं कुर्मः छात्रेण प्रश्नः पृच्छ्यते बहु सम्यक् तत्र यदि वयम् अन्वयं कुर्मः चेत् छात्रः पृच्छति छात्रः कं पृच्छति प्रश्नं पृच्छति तो कर्मणि प्रयोगे कर्मपदस्य प्राधान्यं तो प्रश्नः पृच्छ्यते केन छात्रेण प्रश्नः पृच्छ्यते who did I miss out I'm so sorry I'm sure I missed out somebody who did I miss out anybody कस्य नाम विस्मृतं मया कस्यापि न वा सर्वे उक्तवन्तः वा दशजनाः एव सन्ति वा अत्र उत्तमम् अग्रे सरामः अग्रे अग्रिमं तत्र अग्रिमः अभ्यासः अस्ति ओ अस्माकं समयः अतीतः वा न महोदय कदा आरम्भं कृतवन्तः तो इदानीं समयः अतीतः खलु Last time I went overtime, so I was just trying to make sure I didn't go overtime this time. Okay. It's only 1 hour, no 1.5 hours. Is it 1 hour or 1.5 hour class? 90 minutes? It's a 1 hour class. Okay. I went way overtime last time. Nobody told me. When you are happy, you don't complain. Sorry? When you are happy, you don't complain. No, there's one thing. नारायणन महोदय नास्ति नारायण महोदय नास्ति he will तेन स्नानं भवति कंप्लेन केन करिष्यति तेन एव क्रियते सम्यक् एव Zoom crossfire, no? Sorry? Unless Zoom, what do you call, conflict. That's right. No problem. That's right. So there's no reminder. I have to remember, and I usually forget. I'm used to staying till 10 o'clock, but it's 9:30, so I just wanted to be careful. Last time also I went way overtime. When the video recording came and it was like 1 hour 45 minutes, I was like, what did I do? Nobody reminded me. Anyway, two classes. Mahodaya, the classes are so good that we would like to have it extended half an hour more every time, unless and until you have an objection, because we really enjoy it. We look forward to it. Oh, so I'm glad to hear that. If it is 1.5 hours, we have absolutely no. I mean, like we will be gladly accepting the time that you can allot for us. It's possible from your end. श्रीमन् अत्र आगच्छति
तदेव महोदय भवान् सम्यक् उक्तवान् सः आगत्य सः अत्र आगम्य उक्तवान् किम् अभवत् भवत्याः श्वः पाठशालां भविष्यति खलु मम समयः अस्ति इति उक्तवान् आम् तस्य समयः सम्यक् एव श्वः मम विरामदिनानन्तरं प्रथमदिनम् अस्ति पाठशालायाः तो इदानीं किञ्चित् कार्यमस्ति मह्यं करणीयम् इदानीं मया करणीयं तो इदानीं समापयामः बट as I said we only did 2 abhyasas but don't worry about the speed at which we go. I usually tend to ask more questions and change the way that the format that the सम्भाषणम् आवश्यकम् आम् तदेव सम्भाषण कक्षा अस्ति खलु न आवश्यकम् अनुमोदय एकः प्रश्नः अस्ति अहं क्लास्रूम् मध्ये सम्भाषण फोल्डर् न प्राप्नोमि only Lata 5 and Session 5 there is no सम्भाषण अभ्यास folder. Okay, I will add you right now if you tell me or wait let इदानीं समापयामः don't go and I will just add you into the classroom. Okay, thank you. इदानीं शान्तिमन्त्रम् उक्त्वा गच्छामः. कञ्चन महोदय भवती वदति वा? आं महोदय अहं वदामि ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् धन्यवादः सर्वेभ्यः धन्यवादाः एकनिमिषम्